अथ सीतारामविवाहो नाम 370तमः सर्गः। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम् तस्मिंस्तु दिवसे वीरो युधाजित् समुपेयिवान्। राजा दशरथः यस्मिन् दिवसे उत्तमं गोदानं चक्रे तस्मिन् दिवसे शूरो युधाजित् तम् उपेयिवान्। पुत्रः केकयराजस्य साक्षात् भरतमातुलः दृष्ट्वा पृष्ट्वा च कुशलम् राजानमिदमब्रवीत्। केकयराजस्य पुत्रः साक्षात् भरतमातुलो युधाजित् राजानं दशरथं दृष्ट्वा कुशलं पृष्ट्वा इदम् अब्रवीत्। केकयाधिपती राजा स्नेहात् कुशलमब्रवीत्। येषाम् कुशलकामोऽसि तेषाम् सम्प्रत्यनामयम्। केकय अधिपति राजा स्नेहात् कुशलम् अब्रवीत्। त्वम् येषां कुशलकामः असि तेषां सम्प्रति अनामयम्। स्वश्रियम् मम राजेन्द्र द्रष्टुकामो महीपतिः तदर्थमुपयातोऽहमयोध्याम् रघुनन्दन। रघुनन्दन राजेन्द्र दशरथ महीपतिः मम स्वश्रियं भरतं द्रष्टुकामः, तत् अर्थम् अहम् अयोध्याम् उपयातः। श्रुत्वा त्वहमयोध्यायाम् विवाहार्थम् तवात्मजान् मिथिलामुपयातांस्तु त्वया सह महीपते त्वरयाभ्युपयातोऽहम् द्रष्टुकामस्वसुः सुतम्। महीपते अहम् अयोध्यायां तव आत्मजान् त्वया सह विवाह अर्थं मिथिलाम् उपयातान् श्रुत्वा स्वसुः सुतं भरतं द्रष्टुकामः त्वरया अभ्युपयातः। अथ राजा दशरथः प्रियातिथिमुपस्थितम् दृष्ट्वा परमसत्कारैः पूजनार्हमपूजयत्। अथ राजा दशरथः उपस्थितं पूजार्हं प्रिय अतिथिं युधाजितं दृष्ट्वा परमसत्कारैः समपूजयत्। ततस्तामुषितो रात्रिम् सह पुत्रैर्महात्मभिः प्रभाते पुनरुत्थाय कृत्वा कर्माणि तत्त्ववित् ऋषींस्तदा पुरस्कृत्य यज्ञवाटमुपागमत्। ततः तां रात्रिं महात्मभिः पुत्रैः सह उषितः पुनः प्रभाते उत्थाय तत्त्ववित् कर्माणि कृत्वा तदा ऋषीन् पुरस्कृत्य यज्ञवाटम् उपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः वसिष्ठम् पुरतः कृत्वा महर्षीनपरानपि। युक्ते विजये मुहूर्ते रामः सर्व आभरणभूषितैः भ्रातृभिः सहितः कृतकौतुकमङ्गलः वसिष्ठम् अपरान् महर्षीन् अपि पुरतः कृत्वा पितुः समीपम् आश्रित्य भ्रातृभिः आवृतः तस्थौ। वसिष्ठो भगवानेत्य वैदेहमिदमब्रवीत्। राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठो दातारमभिकाङ्क्षते। भगवान् वसिष्ठः वैदेहं जनकम् एत्य इदम् अब्रवीत्। राजन् नरवरश्रेष्ठ राजा दशरथः कृतकौतुकमङ्गलैः पुत्रैः दातारम् अभिकाङ्क्षते। दातृप्रतिग्रहीतृभ्याम् सर्वार्थाः सम्भवन्ति स्वधर्मम् प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम्। दातृप्रतिगृहीतृभ्यां सर्व अर्थाः सम्भवन्ति, उत्तमं वैवाह्यं कृत्वा स्वधर्मं प्रतिपद्यस्व। इत्युक्तः परमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यम् परमधर्मवित्। महात्मना वसिष्ठेन इति उक्तः परम उदारो महातेजा जनकः परमधर्मवित् वाक्यं प्रति उवाच। कस्थितः प्रतिहारो मे कस्याज्ञाम् सम्प्रतीक्षते स्वगृहे को विचारोऽस्ति यथा राज्यमिदम् तव। मे प्रतिहारः कः, स्थितः कस्य आज्ञा सम्प्रतीक्षते, स्वगृहे को विचारः अस्ति इदं राज्यं तव यथा। कृतकौतुक सर्वस्वा वेदिमूलमुपागताः मम कन्या मुनिश्रेष्ठ दीप्ता वह्नेरिवार्चिषः। मुनिश्रेष्ठ मम कन्या कृतकौतुक सर्वस्व वह्ने अर्चिष इव दीप्ता वेदिमूलम् उपागताः। सद्योऽहम् तत्प्रतीक्षोऽस्मि वेद्यामस्याम् प्रतिष्ठितः
अविघ्नम् क्रियताम् सर्वम् किमर्थम् हि विलम्ब्यते सद्यः अहम् अस्यां वेद्यां प्रतिष्ठितः त्वत्प्रतीक्षः अस्मि। राजा अविघ्नं कुरुताम्, किमर्थं विलम्ब्यते? तद्वाक्यम् जनकेनोक्तम् श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि तदा दशरथः जनकेन उक्तं तद्वाक्यं श्रुत्वा सर्वान् सुतान् ऋषिगणान् अपि प्रवेशयामास। ततो राजा विदेहानाम् वसिष्ठमिदमब्रवीत् कारयस्व ऋषे सर्वाम् ऋषिभिः सह धार्मिका रामस्य लोकरामस्य क्रियाम् वैवाहिकीम् प्रभो। ततः विदेहानां राजा जनकः वसिष्ठम् इदम् अब्रवीत्, धार्मिक ऋषे प्रभो, लोकरामस्य रामस्य सर्वं वैवाहिकीं क्रियां ऋषिभिः सह कारयस्व। तथेत्युक्त्वा तु जनकम् वसिष्ठो भगवान् ऋषिः विश्वामित्रम् पुरस्कृत्य शतानन्दम् च धार्मिकम् प्रभामध्ये तु विधिवद्वेदिम् कृत्वा महातपाः फलम् चकारताम् वेदिम् गन्धपुष्पैः समन्ततः सुवर्णपालिकाभिश्च चित्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैः शरावैश्च धूपपात्रैः सधूपकैः शङ्खपात्रैः स्रुवैस्रग्भिः पात्रैरर्घ्यादिपूजितैः लाजपूर्णैश्च पात्रीभिरक्षतैरपि संस्कृतैः। महातपा भगवान् ऋषिर्वसिष्ठः जनकं तथा इति उक्त्वा विश्वामित्रं धार्मिकं शतानन्दं च पुरस्कृत्य प्रपामध्ये विधिवत् वेदिं कृत्वा गन्धपुष्पैः सुवर्णपालिकाभिः स अंकुरैः चित्रकुम्भैः अंकुराढ्यैः शरावैः सधूपकैः धूपपात्रैः शङ्खपात्रैः श्रुवैस्रुग्भिः अर्घ्यादिपूरितैः पात्रैः लाजपूर्णैः पात्रिभिः अभिसंस्कृतैः अक्षतैः समन्ततः तां वेदिम् अलञ्चकार। दर्भैः समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमाधाय तम् वेद्याम् विधिमन्त्रपुरस्कृतम् जुहावाग्नौ महातेजा वसिष्ठो मुनिपुङ्गवः। महातेजा भगवान् ऋषिर्वसिष्ठः समै दर्भैः समास्तीर्य विधिवत् मन्त्रपूर्वकम् वेद्याम् अग्निम् आदाय विधिमन्त्रपूर्वकम् अग्नौ जुहाव। ततः सीताम् समानीय सर्वाभरणभूषिताम् समक्षमग्नेः संस्थाप्य राघवाभिमुखे तदा अब्रवीज्जनको राजा कौसल्यानन्दवर्धनम्। ततः राजा जनकः सर्व आभरणभूषितां सीतां समानीय अग्ने समक्षम राघव अभिमुखे संस्थाप्य तदा कौसल्या आनन्दवर्धनं रामम् अब्रवीत्, इयम् सीता मम सुता सह धर्मचरीतवा प्रतीच्छचैनाम् भद्रन्ते पाणिम् गृह्णीष्व पाणिना। मम सुता इयं सीता तव सहधर्मचारी, एनां प्रतीच्छ पाणिं पाणिना गृह्णीष्व ते भद्रम्। पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतम् जलम् तदा। महाभागा पतिव्रता सदा छाया इव अनुगता इति उक्त्वा तदा राजा जनकः मन्त्रपूतं जलं प्राक्षिपत्। साधु साध्विति देवानाम् ऋषीणाम् वदताम् तदा देवदुन्दुभिर्घोषः पुष्पवर्षो महानभूत्। तदा साधु साधु इति देवानां ऋषीणां वदतां देवदुन्दुभिर्घोषः महान् पुष्पवर्षम् अभूत्। एवम् दत्त्वा सुताम् सीताम् मन्त्रोदकपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुतः। एवं मन्त्र उदक पुरस्कृतां सुतां सीतां दत्त्वा हर्षेण अभिपरिप्लुतो राजा जनकः अब्रवीत्, लक्ष्मणागच्छ भद्रम् ते ऊर्मिलामुद्यताम् मया प्रतीच्छ पाणिम् गृह्णीष्व मा भूत्कालस्य पर्ययः। लक्ष्मण आगच्छ मया उद्यताम् ऊर्मिलां प्रतीच्छ पाणिं गृह्णीष्व कालस्य पर्ययो मा भूत् ते भद्रम्। तमेवमुक्त्वा जनको भरतम् चाभ्यभाषत गृहाण पाणिम् माण्डव्याः पाणिना रघुनन्दन। जनकः तं लक्ष्मणम् एवम् उक्त्वा भरतं च अभ्यभाषत।
रघुनन्दन पाणिना माण्डव्याः पाणिं गृहाण। शत्रुघ्नं चापि धर्मात्मा अब्रवीन्मिथिलेश्वरः श्रुतकीर्तेर्महाबाहो पाणिं गृह्णीष्व पाणिना। धर्मात्मा मिथिलेश्वरो जनकः शत्रुघ्नं चापि अब्रवीत्, महाबाहो पाणिना श्रुतकीर्त्याः पाणिं गृह्णीष्व। सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः। काकुत्स्थ भवन्तः सर्वे पत्नीभिः सौम्याः सुचरितव्रताः सन्तु, कालस्य पर्ययो मा भूत्। जनकस्य वचः श्रुत्वा पाणीन् पाणिभिरस्पृशन् चत्वारस्ते च तसॄणाम् वसिष्ठस्य मते स्थिताः। जनकस्य वचः श्रुत्वा वसिष्ठस्य मते स्थिताः ते चत्वारः पाणिभिः चतुस्ॄणां पाणीन् आस्पृशन्। अग्निम् प्रदक्षिणम् कृत्वा वेदिम् राजानमेव च ऋषींश्चापि महात्मानः सह भार्या रघूद्वहाः यथोक्तेन ततश्चक्रुर्विवाहम् विधिपूर्वकम्। महात्मानो रघुसत्तमाः सह भार्या अग्निं वेदिं राजानं जनकं ऋषींश्च प्रदक्षिणं कृत्वा यथा उक्तेन तथा विधिपूर्वकं विवाहं चक्रुः। पुष्पवृष्टिर्महत्यासीदन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिर्घोषैर्गीतवादित्रनिस्वनैः नृतश्चाप्सरः सङ्घा गन्धर्वाश्च जगुःकलम् विवाहे रघुमुख्यानाम् तदद्भुतमदृश्यत। अंतरिक्षात् सुभास्वरा महति पुष्पवृष्टिः आसीत्। दिव्यदुन्दुभिर्घोषैः गीतवादित्रनिस्वनैः अप्सरसङ्गा नृतुः गन्धर्वाः कलं जगुः। रघुमुख्यानां विवाहे तत् अद्भुतम् अदृश्यत। ईदृशे वर्तमाने तु तूर्योद्धृष्टनिनादिते त्रिरग्यन्ते परिक्रम्य ऊहुर्भार्यामहौजसः। ईदृशे तूर्य उद्घुष्ट निनादिते वर्तमाने महोजसस्ते त्रिः अग्निं परिक्रम्य भार्या ऊहुः। अथोपकार्यम् जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षि सङ्घः सबान्धवः। अथ ते रघुनन्दनाः सभार्या उपकार्यं जग्मुः। सर्षि सङ्घः सबान्धवः राजा दशरथः अपि पश्यन् अनुययौ। इति आर्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे सीताराम विवाहो नाम 370तमः सर्गः।